महसे क्रोषा न बध आक्रदांदुभ्या घात अवरस्पराय श्रुभ्योजन सन्ध्याभ्य मौन बृहत्सम भूत जागरण अभू तुलाय इवा निजम् वर्णाय हिरण्यकारम् विश्वेभ्यो देवेभ्यस्य मनम् पश्चाद्दोषाय ग्लावम् अद्य जनवासिनम् प्रियभ्या अवगल्भम्

त्रि कृष्णं विङ्गाषम् वाचे पुरुषमालभते प्राणमप्राणम् ज्ञानम जानवसानन्तानुवायवे मनश्चन्द्रमसे विभ्य श्रोत्रम् मय पुरुषम् अथैतान रूपेभ्यालभते अति

గోదావరి ఛానల్ను సబ్స్క్రైబ్ చేయండి లైక్ చేయండి షేర్ చేయండి